శ్రీ శ్రీనివాసం శ్రీతపారిజాతం శ్రీనివాసం వషత్కారాయ శ్రీ శ్రీనివాసం अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदौ यो ह वै नारायणस्याष्टाक्षरं वैकुण्ठभुवनलोकं गमिष्यते तदिदं परं पुण्डरीकं विज्ञानगणं तस्मै सर्वभूतस्तमेको नारायणं आप्यायस्व समेतुते विश्वदत्सो अवश्रियं महामानस्य बलवादारणाय मनुष्येन्द्रः आगे तत्सदोषदेः मनुमत्वादिवसुब्रजः मनुवान्नो वनस्पते मनुमाकुम्मस्तसूर्यः माघ्रीका सहस्रशीर्षः पुरुषः सहस्राक्ष सहस्रपाद सभूमिं विश्वतो वृत्वात् अस्य तिष्ठत्यशान्तनो पुरुष एवेदमो सर्वो यद्भूतं यच्छभव्यो उदामृतत्वस्येषानः यदन्येनाधियो अरे एतावानश्वरात् पुनः ततो विश्वं चक्रामन् साधनानशने अभि तस्मात् विराजो अधिपुरुषः सजातो अत्यरिष्टः पश्चात् भूमिमधो पुरुषव्याघ्रः तेन एवायजन्त साध्यार्षयक्षये तस्मात् यज्ञाक्षरवरः बृहत्सामानि जग्मिरे तस्मादश्वाजायन्त ये देवो यातनः गावो हयज्ञिने तस्मात् जातायामयः यत्पुरुषं यदनुः कैराम्यकल्पयन् मुखं किमस्य गौ बाहु रूपः
बाहुरालिन्यकृतः पूर्वोदरस्य यद्वैश्यः पद्भ्यां श्रोत्रो अजायत चन्द्रमा मनसो जातः चक्षो सहवीर्यं करवावहे तेजस्विनावधीतमस्तु मा विद्विषावहे ॐ शान्ति शान्ति शान्तिः शन्नो मित्रस्य वरुणः शन्नो भवत्पर्यमा त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि रकं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारवदतु अवतु माम् अवतु भक्तारो ॐ शान्ति शान्ति शान्तिः शीक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलो सामसन्तानः इत्युक्तश्रेक्षाध्यायः सह नौ यशः सहनो ब्रह्मवर्चसो अधातः संहिताया उपनिषदुं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मो सामः संहिता इत्याचक्षते अधादिलोको सन्धानो इत्यधिलोको अधादिज्योतिषो अग्निपूर्वो आदित्य उत्तर रूपो आपस्कन्धेः वैद्युतस्तनार्यः पूर्व रूपो अन्ते वास्युत्तर रूपो विद्या स्कन्धेः प्रवचनगु सन्धानो इत्यधि विद्यो अधादिप्रजो माता संहिता व्याख्याता वेदा सन्धीयते प्रजया पशुरे ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यश्चन्दसा वृषभो विश्वरूपः छन्दोऽद्यो च मृगात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासो शरीरं मे विचर्षणो जिह्वा मे मधुमत्तमा कर्णाभ्यां घोरिविश्रुवो ब्रह्मणः कोशोऽसि मेधया पीतः श्रुतं मे गोपाय आवहन्ति वितन्वानः कुर्वाणा चीरमात्मनः वासागुं सुममगावश्च इमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा क्षमायन्तु ब्रह्मचारिणः स्वाहा यशोजने साधु स्वाहा श्रेयान्वस्य सोसाधि स्वाहा तन्त्वाभगं प्रविशामि स्वाहा समाभगं प्रविश स्वाहा तस्मिन् सहस्रशाते विभगाहं वैमृते स्वाहा यथा प्रवतायन्ते यथा मासाहर्जरो एवं मां ब्रह्मचारिणः जागरायन्तु सर्वत्र स्वाहा सर्वे लोका महीयन्ते भूरि इव अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगुंसि महीयन्ते भूरि इव रथः भुव इति सामान्ये सुवरित्यगुंसि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरि वै प्राणः भुव इत्यपानः सुवरिति ज्ञानः मह इत्यन्नो अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एता चतस्रश्चतुर्धा चतस्रश्चतस्रोऽव्याः हृदयः तायो वेद स वेद ब्रह्मा
सर्वेऽस्मै देव बलिमा वहन्ते स य एषोऽन्तरहृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवते आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामं मन आनन्दो स आत्मा इत्यभिभूतो अधाध्यात्मो प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनोवाक्त्रक चर्ममागुं सद्गस्तावास्ति मज्जा एतदिति विधाय ऋषिरवोचत् पान्तं वा इदगुं सर्वो पान्ते नैव पान्त्यग्गस्पृणोति ते ओमिति ब्रह्मा ओमितीदगुं सर्वो ओमित्येतन्कृतिहस्मा अप्योश्रा श्रावयन्ति ओमिति सामानि गायन्ति च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तप इति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने एवेति गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणगुं सवर्चसो सुमेधा अमृतोक्षितः इति त्रिशङ्कोर्वेदानुवचनो वेदमनुजाचार्यस्तेवातिमनुजा श्री सत्यं वरप्रजातन्तुमयवच्छेत्सीः सत्यान्न प्रमथितव्यो धर्मान्न प्रमथितव्यो कुशलान्न प्रमथितव्यो भूत्यैन्न प्रमथितव्यो स्वाध्याय प्रवचनाभ्यान्न प्रमथितव्यो देवपितृकार्याभ्यान्न प्रमथितव्यो मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चामुच्चेयागुंसेयो अश्रद्धया देयो श्रिया देयो क्रिया देयो धिया देयो संविदा देयो अखयन्ते कर्मविचित्रावा वृद्धविचित्रावास्याच एतत्र ब्राह्मणास्त्वं हरिषिणः युक्त्वा आयुक्ताः आयुक्षा धर्मकामास्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः अथा षण्णो भवत्पर्यमा षण्ण इन्द्रो बृहस्पतिः षण्णो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशो रतमवादिशो सत्यमवादिशो तन्मावेद तद्भक्तारमावेद आवीन्माम् आवेद भक्तारो जात जात
सम्पदकं सदा पश्यन्ति सूरयः दिवीव चक्षुरादजं तद्विप्रासोऽभिमन्यवो जागर्वान् तत्समिन्दते विष्णोर्यत्परमं पदं पर्याप्यानन्दराजाय सर्वस्वमोदिराष्ट्रमुत्तममानोति सर्वस्याप्ते सर्वच्चरित्रे सर्वमेव तेनाप्नोति सर्वं जयते नारायणाय विद्महे वासुदेवाय धीमहि सर्वसिद्ध्यै च धीमहि ओम गोविंदा इदै कुमेडेड त्रिविकुम दनोर तोवया नटे नाबाचेवो अतेनिन कामंगल वाते योजंबावाय मंगगरल गडै इंदवारवनै के तवनै इंगल तिरवगत्तु चैलयार चटिरैंगी अंगवरे कोंडवाத்தை அணிபுலவை ஐங்கவல ரந்தரியல் மட்டர் விரான் ஓதை சுண்ண செங்கதமலவானை முப்பதம் ஜப்பாமே ஈங்கபுசுரை பாரிரு நின்றமான் வரை தோள் செங்கன் திருவகத்து செல்வன் திருவாரால் எங்கும் திருவரல் பெற்று இம்பருமோடும் நின்றோடும் திருவின்றியாயிரம் வல்லாண்டு வடிவாய் வளர்வார்பினில் வாழ்வு விண்ணம் கையும் வல்லாண்டு வடிவாய் சோதி விடத்தெரியும் சுடராயும் பல்லாண்டு படைப்போர் பொக்கமலங்கோ அப்பாஞ்ச சென்னியமும் பல்லாண்டே श्रीमंडल श्रीरंग श्रीमलभद्रवामनंदया श्रीमंडल श्रीरंग श्रीमलभद्रवामनंदया नमः श्रीराधाय कुंतीरहरजन्मने तथादलद्धवरम प्राप्त कैंकर्यसादिने श्रीजयजयपात्रं श्रीमत्यादि गुणार्णवं यतीन्द्र प्रवणं वन्दे रत्नरामातरं मुनिं वाजनिर्वाय मुनिपर्वैमानकवाळ्वाळ் மனவாளமாமுனிவருள்ளாழ்வண்ண வாசந்திருவாய் முனிப்பொருளைமான்யரைத்தோள் பெருங்கடலைக்கும் செய்யதாம் வைத்தாங்கே வாங்கியே செய்யமார் குங்குரோடுமான் நமः శ్రీ శ్రీనివాసం శ్రీ వెంకటేశం మనసస్మరామి ధాత్రే నమః శ్రీ శ్రీనివాసం శ్రీ వెంకటేశం మనసస్మరామి విధాత్రే నమః శ్రీ శ్రీనివాసం శ్రీ వెంకటేశం మనసస్మరామి ఋషికేశాయ నమః శ్రీ శ్రీనివాసం శ్రీ వెంకటేశం మనసస్మరామి పద్మనాభాయ శ్రీ శ్రీనివాసం శ్రీ వెంకటేశం మనసస్మరామి అమర ప్రభవే నమః శ్రీ శ్రీనివాసం శ్రీ వెంకటేశం మనసస్మరామి విశ్వకర్మణ్యే నమః శ్రీ శ్రీనివాసం శ్రీ